ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीते अथ प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच, धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः, मामकाः पाण्डवाश्चैव, किमकुर्वत सञ्जय? सञ्जय उवाच, दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्, पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि, युयुधानो विराटश्च द्रुपदश्च महारथः, दृष्टकेतुश्चेकितानः, काशीराजश्च वीर्यवान्, पुरुजित्कुन्तिभोजश्च, शैभ्यश्च नरपुङ्गवः, युधामन्युश्च विक्रान्तः, उत्तमौजाश्च वीर्यवान्, सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तानि भो धद्विजोत्तम, नायका मम सैन्यस्य सङ्गार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः, अश्वत्थामविकर्णश्च सौमदत्तिष्ठदैव च, अन्ये च बहवः शूरः मदर्थे त्यक्तजीविताः, नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम्, पर्याप्तं द्विदमेतेषां बलं भीमाभिरक्षितम्, अयनेषु च सर्वेषु यथा भागमवस्थिताः, भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं पुरुरुद्धः पितामहः, सिंहनाथौ विनोद्योच्चैः शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च पणवानखगोमुखाः सहसैवाभ्यहन्यन्ता, सशब्दस्तुमुलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव, दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशः, देवदत्तं धनञ्जयः, पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः, अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः, नकुलः सहदेवश्च सुघोषमणिपुष्पकौ, काश्यश्च परमेश्वासाः, शिखण्डी च महारथः, दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः, द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते, सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्, सघोषो दात्र राष्ट्राणां हृदयानि व्यधारयत्, नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा दात्र राष्ट्रान् कपिध्वजः, प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः, ऋषिकेशं तदा वाक्यम् इदमाहामहीपते। अर्जुन उवाच, सेनयोरुभयोर्मध्ये रथं स्थापय मे च्युत,
यावदेतान् निरीक्षेऽहं योधुकामनवस्थितान् तैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः दात्रराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचकीर्षिवः। सञ्जय उवाच एवमुक्तो ऋषिकेशः गुढाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यस्थितान् पार्थ पितृनथा पितामहान् आचार्यान् मातुलान् भ्रात्रान् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्रते हस्तात् चक्ष्वैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयन् कृष्ण न च राज्यन् सुखानि च खिन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगः सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरपुत्राः तथैव च पितामहाः मातुलाश्वशुराः पौत्राः शाल्याः सम्बन्धिनस्तथा एतानहन्तुमिच्छामि नथोपि मधुसूदन अपि त्रैलोक्यराजस्य एतोः किन्नु महीकृते निहत्यदात्र राष्ट्रान्नः का प्रीतिस्या जनार्दन पापमेवाश्रयेदस्मान् हत्वैतान् ततायिनः तस्मान्नार्ह वयं हन्तुम् धातृराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखी न स्याम माधव यद्यपेतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापदस्मान्निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यर्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वाष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदक्रियः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्स्याध्यन्ते जातिधर्माः
कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो बथ महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यते यदि माम प्रतीकारम् अशस्त्रं शस्त्रबाणयः दात्रराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः।